सर्वः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। एवं ह्यः वेदांत विषये अथवा विषयः आरब्धः। तत्र वेदान्ते अथवा उपनिषत्सु कः अधिकारी भवति इत्यस्मिन् विषये विचारः आरब्धः। अधिकारी इत्युक्तौ सः अधिगत अखिल वेदार्थः भवेत्। पुनश्च काम्यनिषिद्धं कर्मद्वयमपि वर्जयित्वा नित्यनैमित्तिकादिकं प्रतिदिनम् अनुष्ठानं कुर्यात्। अनन्तरं किं समाधिषट्कसम्पन्नः भवेत् इत्यत्र समाप्तम् आसीत्। तत्र स्लैड् पश्यामः पीपीटी मध्ये। समाधिषट्कसम्पत्तिः इत्यस्य कः अर्थः इति प्रश्नः। शमादयः षट् के ते? अग्रे गच्छन्तु, अग्रे अग्रे, नेक्स्ट नेक्स्ट नेक्स्ट। हाँ, अत्र भवतु, पूर्वं पूर्वम् अत्रैव। शमः दमः तितिक्षा उपरति समाधान श्रद्धा इत्येवं षट् शमादीनां मध्ये आगच्छति। तर्हि शमः इत्युक्तौ कः अर्थः इति सामान्यतः वदामः। शमः इत्युक्तौ किं, भवन्तः प्ले कुर्वन्तु। शमः इत्युक्तौ कः अर्थः? मनसः निग्रहः एव शमः इत्यर्थः। तर्हि तत्र वदति श्रवणादिव्यतिरिक्तेभ्यः इन्द्रियेभ्यः मनसः निग्रहः इति। श्रवणादिव्यतिरिक्तं किं तर्हि? श्रवण मनन निधिध्यासन। श्रवणम् इत्युक्तौ कः अर्थः? श्रवणं, श्रोतव्यं, श्रवणं। मननम् इत्यस्य यत् श्रुतं पूर्वं तस्यैव पुनः पुनः विचारणं मनसि, तस्य विषये एव ध्यानं, तत्तु मननम् इति कथ्यते। निधिध्यासनम् इत्युक्तौ कांटेम्प्लेशन ऑन द सेम थिंग। निधिध्यासनम् इति तत् सत्यं वा असत्यं विवेचनं, तत्तु निधिध्यासने आगच्छति। प्राक्टिसिंग, हाँ प्राक्टिसिंग सत्यं। प्राक्टिसिंग इत्यस्य अर्थः हाँ तदेव। तद्विषयकचिन्तनं मननमिति। तदग्रे च ये च विषयाः समीचीनतया अधिगताः तान् अस्माकम् आचरणे आनयनम् इत्यस्मिन् अर्थे निधिध्यासनमिति। सत्यं। सो एवम् एतत्त्रयं त्यक्त्वा अन्यत्र इन्द्रियाणां गमनं न भवेत् इत्यर्थः। किमर्थम्? इदानीं प्रश्नः कः अस्ति? विरज्य विषयव्रातान् दोषदृष्ट्या मुहुर्मुहुः स्वलक्ष्ये नियतावस्था मनसः शमोच्यते। इन्द्रियाणां निग्रहणम् इति स्वीकुर्मः प्रथमं। तेषाम् इन्द्रियाणां कुत्रचित् इन्द्रियाणि कुत्रचित् न गच्छेयुः, तथा निग्रहणं मनसः कार्यं। तर्हि कुत्र कुत्र इन्द्रियं न गच्छेत्? यत्किञ्चित् अहं पश्यामि, किञ्चित् सुन्दरं स्थानं वा पुष्पं वा किमपि, तद्विषये पुनः एतत् सुन्दरमस्ति, अपेक्षितम् इत्यादि इत्यादिषु मम इन्द्रियं चक्षुः वा कर्णः वा इत्येवं दृष्टिः वा श्रोत्रं वा न गच्छेत्। परन्तु तर्हि श्रवणम् अस्ति खलु, गुरूपदेशं श्रोतव्यं भवति, तद्विषये कः अर्थः? इन्द्रियं तत्र गच्छेत्, तज्ज्ञायेत। तर्हि कः विचारः इत्युक्तौ श्रवण मनन निधिध्यासन, एतत्त्रयं त्यक्त्वा अन्यद् न किञ्चित् कुर्यात् इत्यर्थः। यदि करणीयमस्ति अथवा यदि इन्द्रियाणां गमनम् अस्ति तर्हि केवलं कुत्र? श्रवणे, निधिध्यासने, मनने च इत्यर्थः। उदाहरणार्थं कथम्? इदानीम् एकम् आश्रमस्य नियमनम् अस्ति। किं नियमनमस्ति? केऽपि बहिः न आगच्छेयुः इति अस्ति। केऽपि तत्र क्रीडार्थं न गच्छेयुः इति। यदि स्वामिनः प्रेमदीपम् आह्वयन्ति तर्हि किं कुर्मः? तर्हि यदि स्वामिनः आह्वयन्ति, स्वामिनः अथवा स्वामिनां सत्सङ्गं सर्वदा पश्येयुः, परन्तु अन्यद् यत्किञ्चित् न पश्येयुः इत्यर्थः। तद्वदेव श्रवणमनननिधिध्यासने केवलम् अस्माकम् इन्द्रियाणाम् उपयोगः करणीयः। तद् अतिरिच्य अन्यत्र विषयेषु अस्माकं मनः न गच्छेत् इत्यर्थः। तावदेव। तदेव विरज्य विषयव्रातान्, विषयं त्यक्त्वा कुत्रापि विषयेषु न गच्छेयुः। विरज्य, तत्र विरक्तिः।
दोषदृष्ट्या किमर्थं तत्र दोषाः भवन्ति इत्यर्थः मुहुर्मुहुः पुनः पुनः तत्र न गच्छेयुः स्वलक्ष्ये अस्माकं लक्ष्यं किं मननं वा निधिध्यासनं वा तत् अस्माकं लक्ष्यम् अस्ति तत्र एव मनसः स्थापनम् अतः नियतावस्था नित्येन मनसः अवस्था तत्र भवेत् कुत्र स्वलक्ष्ये मनने निधिध्यासने श्रवणे एतत् क्षमा इति नाम्ना कथ्यते तर्हि क्षमः इत्यस्य कः इत्युक्तम् इदानीं विषये सारी पूर्वं शमः इत्युक्तौ इन्द्रियाणां निग्रहः इत्युक्तं दमः इत्यस्य मनसः निग्रहः इत्युच्यते तावदेव विषयेभ्यः परावर्त्य स्थापनं स्वस्वगोलके इदानीं मम इन्द्रियमस्ति किमस्ति चक्षुषु चक्षुः बहिः गच्छति विषयं पश्यति तत्र न गच्छेत् विषयत् इत्युक्तौ अत्र एकम् अस्ति पुष्पम् अत्र एकं गीतम् अस्ति अत्र एकं बहु विशिष्टं वासना अस्ति सुवासना अस्ति पुनश्च यत्किञ्चित् रुचिकरम् अस्ति पुनश्च यत्किञ्चित् उत्तमस्पर्शः अस्ति इत्येवं विषयेषु न गच्छेत् मम इन्द्रियं तत् पश्यामि चेत् पुनः पुनः द्रष्टव्यं मया इति चिन्तनं न भवेत् अतः इन्द्रियं पुनः स्वस्वगोलके इति गोलकम् इत्युक्तौ इन्द्रियस्थानम् इत्यर्थः चक्षुषः स्थानम् इदं श्रोत्रं तस्य स्थानम् इदं कुतः अहं एतत् वासनां स्वीकरोमि घ्राणस्य स्थानम् इदम् इत्येवं यदस्ति इन्द्रियं तत्रैव सर्वदा भवेत् अन्यत्र न गच्छेत् अतः तत्र अस्ति खलु तत्र चित्रं तद्वत् सर्वमपि इन्द्रियम् इन्द्रियशक्तिं स्वस्मिन्नेव स्थापनं दमः इति रूपेण अतः मया तु अन्यथा उक्तं वा इदानीं दमः इत्युक्तौ इन्द्रियाणामेव निग्रहः शमः इत्युक्तौ मनसः एव निग्रहः तत् सत्यं सम्यक् अस्ति एवञ्च शमः दमः परन्तु कुत्र श्रवण मनन निधिध्यासन एतत् त्रयम् अतिरिच्य अन्यत्र न गच्छेत् इत्यर्थः अतः शमः दमः इति पुनः अग्रिमं स्लैड् दर्शयितुं शक्नुवन्ति कुत्रचित् प्रश्नः अस्ति वा अत्र तावत्पर्यन्तं कश्चन प्रश्नः अस्ति चेत् पृच्छन्तु अस्तु अस्तु पूर्वं अग्रिमं नेक्स्ट् एतदेव उपरतिः तर्हि उपरतिः इति तृतीयः अंशः विद्यते अत्र उच्यते निवर्तितानाम् इन्द्रियाणां विषयेभ्यः उपरमणं विहितानां कर्मणां विधिना परित्यागः वा उपरतिः इति कथ्यते प्रथमम् अंशं स्वीकरोमि तत्र कः अर्थः किमर्थम् इदानीं वासनावशात् सर्वेषां जन्म भवति सर्वेषां कर्म अनुवर्तते इति ज्ञातम् अस्ति अतः विषयेभ्यः इन्द्रियाणां परावर्त्य अत्रैव संस्थापनम् अथवा मनसः निग्रहणम् इत्येतत् बहु सुलभतया साध्यं नास्ति बहु सुलभसाध्यं सर्वदा नास्ति अतः साधकस्यापि बहुवारम् अथवा कदाचित् किं स्यात् पुनः पुनः विषयेषु गमनं स्यात् इन्द्रियाणां पुनः पुनः विषयेषु गमनं स्यात् पुनः पुनः मनसः निग्रहणं न स्यात् तादृशसमये यदा इदानीं पश्यन्तु यदा भवन्तः ध्यानं कुर्वन्तः भवन्ति मनसः एकत्रीकरणम् एकत्र एव एकाग्रता भवति परन्तु कस्मिंश्चित् एकस्मिन् क्षणे किं भवति अन्यत्र कुत्रचित् मनः गच्छति तथा यथा मनः अन्यत्र गच्छति पुनः तद् मनः पुनः स्वीकृत्य अत्रैव स्थापनं यदि बहिः गच्छति पुनः स्वीकरोतु अत्रैव इदानीम् अहं यत्किञ्चित् पश्यन् अस्मि दीपं पश्यन् ध्यानं कुर्वन् अस्मि ओम नमः शिवाय इति रूपेण किमपि तत्र ओम नमः शिवाय इत्यस्य अर्थः कः अहं शिवाय नमस्कारं किमपि तत्र विद्यमानम् अर्थं स्वीकृत्य ध्यानं कुर्वन् भवामि परन्तु मनः अग्रिमक्षणे कुत्र गच्छति किमपि अहं किमपि करणीयमासीत् मया तद् न कृतवान् इति मनः तत्र गच्छति अथवा अस्माकं कार्यालये किमपि अन्यः कश्चन अन्यथा करोति चेत् अहं किं करोमि बहु चिन्तनम् आगच्छति तादृशचिन्तनं यदा आगच्छति ततः मनसः पुनः स्वीकृत्य तच्चिन्तनात् स्वीकृत्य पुनश्च अत्रैव यत्र अहं नमः शिवाय इत्यत्र आसं तत्रैव स्थापनं तद् उपरतिः इति कथ्यते एकः अर्थः अपरः अर्थः विद्यते विहितानां कर्मणां विधिना परित्यागः इति विहितानां कर्मणाम् इत्युक्तौ कः अर्थः ब्रह्मचारिणः कर्म इदमेव
गृहस्थानां कर्म एवमेव अथवा वानप्रस्थिनां कर्म एवमेव इत्येवम् अस्ति। सत्यं खलु? तत्सर्वं सः त्यक्तुं शक्नोति इति मया उक्तमासीत् ह्यः। कदा त्यक्तुं शक्नोति तत्सर्वम् इत्युक्तौ यदा सः सन्न्यासं स्वीकरोति, यदा सः यतिः भवति, तदानीं पूर्वोक्तं सर्वम्। इदानीं पश्यन्तु, यदि कश्चन ब्रह्मचारी अस्ति, सः गृहस्थाश्रमं गन्तुं शक्नोति, परन्तु सः वानप्रस्थं गन्तुं न शक्नोति। परन्तु ब्रह्मचर्य गृहस्थ वानप्रस्थ सन्यास इत्येवम् एकैकशः सः उपरि गच्छेत्। परन्तु सन्यासं ब्रह्मचार्य आश्रमतः साक्षात् स्वीकर्तुं शक्नोति, गृहस्थाश्रमादपि साक्षात् सन्यासं स्वीकर्तुं शक्नोति, वानप्रस्थाश्रमानन्तरं सन्यासाश्रमः वर्तते एव। परन्तु वानप्रस्थ पुनः प्रत्यागमनं न शक्यते। सन्यासतः वा ब्रह्मचर्य, सन्यासतः वानप्रस्थ एवं कर्तुं न शक्यते। पुनश्च तदेव ब्रह्मचर्याश्रमतः वानप्रस्थं गन्तुं न शक्यते, गृहस्थतः साक्षात् किम् अन्यत्र गन्तुं न शक्यते, स्तरशः एव गमनं। परन्तु सन्यासं कुत्रचित् ब्रह्मचर्य आश्रमात् कुतश्चिदपि सः सन्यासं स्वीकर्तुं शक्नोति। अतः सन्यासस्वीकरणानन्तरं तस्य कृते किम् इदानीम् अहं ब्रह्मचारी अस्मि, सो मया तु सन्यासः स्वीक्रियते। ब्रह्मचर्य आश्रमे किं किम् उक्तमस्ति कर्म, तत्सर्वम् अहं त्यक्तुं शक्नोमि, चिन्ता नास्ति। अतः विधिना एव परित्यागः। विधिः कः तर्हि? तत्र सन्यासः, सन्यासाश्रमः एव विधिः। सन्यासाश्रमं यदि गच्छामि तर्हि किं किम् उक्तं ब्रह्मचर्याश्रमे तत् त्यक्तुं शक्नोमि, गृहस्थाश्रमे किम् उक्तं तदपि त्यक्तुं शक्नोमि, वानप्रस्थाश्रमे तद् सर्वमपि त्यक्तुं शक्नोमि। केवलं धर्मस्य एव अनुष्ठानं। सन्यासधर्मे अपि बहु विशिष्ट सम्प्रदायानुसारेण विभिन्नरूपेण करणीयमिति अस्ति। तस्य भोजनं कदा कुर्यात् सः, कीदृशपूजां कुर्यात् सः, कस्य जपं कुर्यात् सः इत्येवं बहु विहितमस्ति तत्र। जपः उपासनादिकं विहितं वर्तते। केवलं तदेव कर्तुं शक्नोति, अन्यत् सर्वं नास्ति। अतः विहितानां कर्मणां विधिना परित्यागः एव उपरतिः इत्यपि अस्ति। एवं बाह्यानाम् अनन्तरम् अग्रिमम् अस्ति नैव तदेव बाह्यानालम्बनं वृत्तेः एषोपरतिरुत्तमः। एतत्तु विवेकचूडामण्यां विद्यमानः श्लोकः। बाह्यस्य अनालम्बनम्, आलम्बनम् इत्युक्तौ आश्रयः इत्यर्थः। बाह्ये विद्यमान विषयाः ये सन्ति तत्र गमनं पुनः पुनः न भवेत् इत्यर्थः तावदेव। यद्यपि गच्छति पुनः प्रत्यागमनं, तदेव उपरतिः इति कथ्यते। एवं तितिक्षा इत्यस्य कः अर्थः? तितिक्षा शीतोष्णादिद्वन्द्वसहिष्णुता। शीतं वा उष्णं वा इत्युक्तौ वैरुध्यं किमपि अस्ति चेत् सुखं दुःखम् उभयमपि समानतया स्वीकारः। सुखं यदि भवति तदानीम् अहं सुखी इति अनुभवः, दुःखं यदा भवति अहं दुःखी इति अनुभवः, तादृशः अनुभवः न भवेत्। द्वयमपि कथं समानतया स्वीकारः। अतः शीतोष्णादिद्वन्द्वसहिष्णुता पूर्वमेव पीपीटी प्रीवियस् एतत् अत्र पुनः एकः श्लोकः अस्ति। सहनं सर्वदुःखानाम् अप्रतीकारपूर्वकं। तदेव सर्वदुःखानां सहनं, कथञ्चित् यत्किञ्चित् दुःखं भवतु तत्र सहनं भवेत् इत्यर्थः। कथं भवति सामान्यतः? कश्चन कोविड् द्वारा मृतः, ओहो एवं जनाः म्रियन्ते इति सामान्य अनुभवः। परन्तु अस्माकं कुटुम्बे एव कश्चन म्रियते चेत् कथं परिस्थितिः? तदानीं सहनं शक्यते वा? कश्चन आगत्य वदति चेत् त्यजतु सर्वं संसारः, भवान् चिन्तां न करोति इत्युक्तौ कोपः आगच्छति। सत्यं खलु? अतः यः कश्चन भवतु, सः अन्यः वा भवतु अस्माकीनः वा भवतु, कस्य यत्किञ्चित् दुःखं भवति तत्र सहनमेव सर्वदा। अस्तु कश्चन गतः अथवा यत्किञ्चित् जातं, तर्हि अग्रे किं करणीयं तद्विषये इति चिन्तनं तावदेव। तदतिरिच्य मम दुःखं जातम् इति यत्किञ्चित् सर्वदा दुःखे एव भवनम्, अथवा मम किमपि उत्तमस्तरः प्राप्तः इति धिया अहं सर्वदा तत्रैव सन्तोषे एव भवनं, पुनः प्रत्यागमनं नास्ति, भूमौ नागच्छति, तादृशस्थितिः न भवेत्। सर्वदा सुखं वा दुःखं वा सहनं सर्वदुःखानां। परन्तु पुनश्च कीदृशं सहनं भवेत्? अप्रतीकारपूर्वकम् इत्युक्तौ तद्दिने मया उक्तं खलु, एषा मम कृते ताडितवती इति चिन्तयामः, अहं तु ताडयितुं न शक्नोमि इति धिया सहनं न शक्नोमि वा न वा इति चिन्तनमेव न भवेत्। तत्र दुःखस्य सहनमेव सर्वदा। अतः प्रतीकारं न कुर्यात् सर्वदा सर्वात्मनः। तदेव तितिक्षा इति कथ्यते। चिन्ताविलापरहितं सा चिन्ताविलापः। तदेव चिन्ता
चिंता अथवा विलापादिकं कुत्र दुःखे न भवेत् इत्यर्थः। सामान्यतः तदेव भवति। यदि दुःखं भवति तर्हि चिन्तनम्, अय्यो एवम् अभूत्, चिन्तनं नास्ति, चिन्ता। यदि दुःखं भवति तर्हि चिन्तनं न भवति, न कस्यापि चिन्ता एव भवति। तथा इत्युक्तौ टेन्स्ड् इति। चिन्तनम् इत्युक्तौ विचारः इत्यर्थः। सर्वेषां यदा दुःखं भवति तदा चिन्ता एव बाधते। तादृश चिंता पुनश्च चिंतया किं भवति, विलापः। विलापः इत्युक्तौ ओ एवम् अभूत्, मम किं करोमि अग्रे इत्यादिकं भवति खलु विलापः। तादृशं चिंता पुनश्च विलाप, एतद्द्वयमपि त्यक्त्वा सहनशीलः एव भूत्वा गमनं भवति खलु, तदेव तितिक्षापदेन कथ्यते। अग्रे नेक्स्ट स्लाइड। इदानीं समाधानं। समाधानम् इत्यस्य कः अर्थः इति प्रश्नः। निगृहीतस्य मनसः श्रवणादौ तदनुगुणविषये च समाधिः समाधानम्। एवं करणेन शमा दमा उपरति तितिक्षा। एवं करणेन किं जातं, मनसः निग्रहः जातः। इदानीं मनः सर्वात्मना मम निग्रहणे अस्ति, अहं मनसः निग्रहणे नास्मि। एकम् अस्ति यन्त्राधीनता इति। यन्त्राधीनता इत्युक्तौ कः अर्थः, एतदेकं यन्त्रं, तदेकं यन्त्रम्, एवं लैपटॉप अथवा कंप्यूटर फोन टैब टीवी इत्यादिकं यन्त्रं। यन्त्राधीनम् इत्यस्य कः अर्थः, यदि कश्चन यन्त्राणाम् अधीने अस्ति, फोन विना अहं भवितुं न शक्नोमि, तद् यन्त्राधीनता। तदेव पुनः अन्यत् कथं कथितुं शक्यते, यस्य नियन्त्रणे यन्त्रम् अस्ति सः यन्त्राधीनः। एवं तद्वत् तत्रापि अहं मनः मम निग्रहे अस्ति, अहं मनसः निग्रहे नास्मि, सः भावः अत्र। मम निग्रहे मनः अस्ति इदानीं। यत् किमर्थं, शमः अनुष्ठितवान्, दमः तदपि अनुष्ठितः मया, तितिक्षा तदपि जातः, अनन्तरं किं जातम्, उपरतिः तदपि अभूत्। इदानीं विद्यमानं समाधानं। समग्रतया मनः मम निग्रहणे एव अस्ति। यदि मम अपेक्षा अस्ति तदानीमेव श्रवणादिषु गच्छति, नास्ति चेत् न गच्छति, तथा स्थितिः। तदानीं केवलं श्रवणादिविषये एवं मनसः निग्रहणं कृत्वा श्रवणमनननिधिध्यासने मम समाधिः सर्वदा भवेत्, तत् समाधानमिति कथ्यते। सर्वदा स्थापनं बुद्धेः शुद्धे ब्रह्मणि सर्वदा, तत् समाधानमित्युक्तं न तु चित्तस्य लालनं। पश्यन्तु, ते उक्तवन्तः यद् सर्वात्मना ब्रह्मणि इत्युक्तौ शुद्धे चैतन्ये मनसः स्थापनं भवेत्, इत्युक्तौ बुद्धेः स्थापनं भवेत्। बुद्धिः सर्वदा सर्वात्मना किं भवेत्, ब्रह्मणि चैतन्ये एव स्थापितं भवेत्। यथा सुषुप्तौ भवति न किञ्चित् अवेदिशमिति, तादृशी स्थितिः जाग्रदवस्थायामपि भवेत्। इत्युक्तौ निद्रा करणीया इत्यर्थः न। जाग्रदवस्थायामपि अहं न कञ्चन पश्यामि, न किञ्चित् चिन्तयामि, तर्हि सुषुप्तिः। तादृशस्थितिः जाग्रदवस्थायामपि, जाग्रद अवस्था इति न भवेत् तदानीं, सुषुप्तिथ्येव अवस्था भवति खलु। तादृश्याम् अवस्थायां मम बुद्धिः भवेत् सर्वदा। इत्युक्तौ शुद्धे ब्रह्मणि सर्वदा स्थापनं भवेत्। तादृशस्थितिः समाधिः इति कथ्यते। तदेव समाधानं। तदतिरिच्य चित्तस्य लालनं न कुरु। चित्तस्य लालनम् इत्युक्तौ मम चित्तम् इच्छति, अहं तत् स्वीकरोमि, अस्तु स्वीकरोतु, अहम् एतद् गानं शृणोमि, अस्तु शृणोतु इति वदामि चेत् यत् चित्तम् आवश्यकमिति चिन्तयति तदहं ददामि इत्यर्थः। इदानीं लघुबालः भवति गृहे, किं करोति सः, मम कृते यत्किञ्चित् क्रीडार्थम् एकं किमपि सैकल् अपेक्षितम्, अस्तु स्वीकरोतु इति। तर्हि तद्वदेव इन्द्रियम्, अहं तदेव गानं पुनः पुनः शृणोमि, किमपि चित्रगीतम्, अस्तु शृणोतु इति वदामि चेत् अहम् इन्द्रियं त्यक्तवान्, तदेव गच्छत् भवति सर्वात्मना सर्वत्र, यत्र कुत्रचित् गच्छति। यदि अहं वदामि एकं बालं, इदानीं बहिः न गच्छतु, इदानीं किमपि रोगः अस्ति सर्वत्र, अतः भवान् गृहस्य अन्तः एव तिष्ठतु इति अहं निग्रहं करोमि। तद्वत् इन्द्रियस्यापि निग्रहणं भवेत्। तत्र एवम् इन्द्रियं निग्रहं कृत्वा अनन्तरं मम बुद्धिं शुद्धे ब्रह्मणि स्थापयेत् अहं। तदा किं सिद्ध्यति, समाधानम् अथवा समाधिः सिद्ध्यति। तर्हि अत्र पश्यन्तु, तदेव मनः बुद्धिः चित्तम् अहङ्कारः इति चत्वारि भवन्ति। तत्र मनसः पुनश्च अहङ्कारस्य एकत्रीकरणम् एकस्मिन् गणे तद्वयं भवति। चित्तं पुनश्च बुद्धिः अन्यस्मिन् गणे भवति सामान्यतः। पुनश्च
मनोबुद्धि किं तत् मनोबुद्धि अहङ्कार चित्तानि नाहमिति कथ्यते खलु। मनः इत्युक्तौ किं भवति तदेव आरम्भे उक्तवान् अहं सङ्कल्पविकल्पात्मकं मनः। अहं तत् स्वीकरोमि वा न वा इति चिन्तनं। Can I take that or not? Whether I can go to that or not? In that thinking is manas. Manas will do that thinking. Okay. Manasa chintanam. Sankalpa vikalpatmakam. Chittam kim karoti? Chittam tadviषये अग्रे अस्ति हाँ मेमोरी किं स्मरणं पुनः पुनः स्मरणं तादृशम्। अहङ्कारः इत्युक्तौ देहे अभिमानः अहङ्कारः। बुद्धिः इत्युक्तौ निश्चयात्मिक चिन्तनं। तत्रापि मनसः पुनश्च अहङ्कारस्य एकस्मिन् गणे, चित्तस्य पुनश्च बुद्धेः एकस्मिन् गणे स्वीकृतवन्तः वेदान्तिनः। अतः बुद्धिः इत्युक्तौ तत्र चित्तमपि अस्ति इत्यर्थः। परन्तु यदा शुद्धे ब्रह्मणि वर्तते तत्र चित्तं स्मरणं न भवति, केवलं बुद्धिः शुद्धा बुद्धिः भवति इत्यर्थः। तद् दर्शयितुं पुनश्च तद्विषये इतोपि विस्तरेण वयं गच्छामः। यदा सृष्टिक्रमः बोध्यते तस्मिन् काले कथं बुद्धेः मनसः अहङ्कारस्य चित्तस्य जननं सृष्टिः भवति इति विचारः अग्रे अस्ति। पुनः तद्विषये इतोपि विस्तृतेन अग्रे पठामः। नेक्स्ट स्लाइड। इदानीं किम् अस्ति? श्रद्धा इति आगच्छति। पश्यन्तु तत्र गुरुणा उपदिष्टवेदान्तवाक्येषु विश्वासः। विश्वासः इत्युक्तौ आङ्ग्लभाषायां किं वदन्ति? तदेव अहम् अतः तद्वयं तत्र स्थापितवान्। इदानीं तत्र अस्ति पिता। पिता किं करोति? स्वबालम् उपरि क्षिपति। बालः किं करोति? भीतः भवति वा? नास्ति, सन्तोषेण हसति। किमर्थं? तस्य श्रद्धा नास्ति, फेत् अस्ति। किमिति फेत् अस्ति? मम पिता अधः अस्ति, सः मां पुनः गृह्णाति इति फेत् अस्ति तस्मिन्। श्रद्धा इत्युक्तौ तत् न अत्र अस्ति खलु। यदि तत्र देवे देवतासु श्रद्धा अस्ति, मम सङ्कष्टसमये देवः अस्ति इति, देवः आगच्छति वा न वा इति द्रष्टुम् अथवा check kartum iti vadamah kalu, whether God will come to save me or not. In that way I didn't go to that crocodile and problem happened. Unknowingly it happened. So God has come because mama vishwasah deve asit. Atah saha vishwasah shraddha iti kathyate. Shraddhayaः direct translation prayena angla bhashayam न स्यात्, न ज्ञायते मह्यं। फेत् इति यदि वदामः कन्नड भाषायां नम्बिके इति वदन्ति खलु, तत्तु फेत् इति भवति। मम तदेव नम्बिके तदस्ति मम पितुः उपरि, अतः अहम् उपरि गच्छामि चेदपि मम पिता गृह्णाति इति फेत् अस्ति इत्यतः अहं सन्तोषम् अनुभवामि। यदि अधः न कोऽपि अस्ति तर्हि किं करोमि? अहं भीतः भवामि खलु। अतः तत्र फेत्, तत्र विश्वासः। तादृशः विश्वासः गुरूपदिष्टवेदान्तवाक्येषु भवेत्। मम गुरुः तत्त्वमसि इत्यादिकम् उक्तवान्, अहम् एकवारं प्रयत्नं करोमि, आत्मा भवति वा न वा इति पश्यामि, तत् विश्वासः न भवति, तत्तु सामान्यतः भवति। अतः विश्वासः इत्युक्तौ सर्वात्मना विश्वासः। तत्र द्विधा चिन्तनं न भवति। अहम् एवं करोमि चेत् एवमेव भवति। किमर्थं? मम गुरुः उपदिष्टवान्, तावदेव। तदेव विश्वासः इति उच्यते। अतः शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यवधारणा सा श्रद्धा कथिता सद्भिः या वस्तु उपलभ्यते। शास्त्रस्य इत्युक्तौ वेदान्तशास्त्रस्य अथवा वेदान्तवाक्यस्य, वेदान्तशास्त्रेषु वेदान्तं किं वदति, वेदान्तः किं वदति ब्रह्मणः विषये अथवा आत्मनः विषये, तादृशविषयेषु सर्वात्मना सत्यबुद्ध्या अवधारणा। तद् अस्ति इति धिया अवधारणम्। अवधारणा इत्युक्तौ अण्डर्स्टाण्डिङ्ग् इत्यर्थः। सत्यत्वबुद्ध्या तद् अस्ति वा न वा इति संशयः विकल्पः नास्ति। तत्र एकमेव चिन्तनम् अस्ति, तावदेव अस्ति इत्यर्थः। इदानीम् अहम् अत्र संस्थाप्य एतद् अस्ति वा न वा इति कश्चन पृच्छामि चेत् अस्ति इति वदन्ति भवन्तः। अस्ति वा न वा इति न ज्ञायते इति न कोऽपि वदति, सत्यं खलु। अहम् एवं करोमि, कति अस्ति अत्र इति भवन्तः चिन्तनं कुर्वन्ति। यदि द्वयम् इति वदन्ति चेत् अहम् एवं दर्शयामि, एकमिति दर्शयति द्वयं दर्शयामि। तत्र किं भवति? सङ्कल्पः विकल्पः द्वयमपि अस्ति, परन्तु अत्र तादृशं नास्ति खलु। अत्र किम्? एतद् अस्ति एव इति चिन्तनं। तद्वत् वेदान्तवाक्येषु पुनश्च गुरु उपदिष्टवाक्येषु च अथवा गुरुवाक्येषु च सर्वात्मना श्रद्धा भवेत्। श्रद्धा किमपि नास्ति। मम गुरुः उक्तवान् एवमिति, तद्वदेव गुरोः अनुसरणम् इत्यर्थः। सत्यबुद्ध्या अवधारणम् अनुसरणञ्च तत्र श्रद्धा इति कथ्यते। सा एवं श्रद्धायाः विषये। तर्हि एवम् अस्ति चेत् किं वस्तूपलभ्यते इत्यस्य अर्थः वस्तु, ब्रह्मवस्तु। वेदान्तवाक्येषु पुनश्च गुरुवाक्येषु किमर्थं श्रद्धा भवेत् इति प्रश्नः स्यात्। यदि तथा प्रश्नः, तर्हि उच्यते यया श्रद्धया
वस्तु ब्रह्म लभ्यते उपलभ्यते तत् निकटम् अहं गच्छामि तादृशी अस्ति श्रद्धा अतः श्रद्धा भवेत् सर्वात्मना इत्यर्थः। यः एवं समाधिषट्क संपन्नः विहित विधिवत् वेद वेदांगम अधीतवान् वेदस्य अर्थमपि ज्ञातवान् जन्मनि जन्मान्तरे वा तादृशः कथमस्ति इदानीम् एतत् समग्रम् अनुष्ठितवान् कश्चन पुरुषः तर्हि सः एवं भवति प्रशान्तचित्तः। जितेन्द्रियः इन्द्रियं जितः चित्तं शान्तमस्ति प्रहीण किं तत् न ज्ञायते प्रहीण दोषाय दोषः न सन्ति यथा उक्तकार्येण यथा गुरुः वदति तद्वत् करोति। सो गुणान्विताय सर्वगुणसम्पन्नः अस्ति तादृशाय शिष्य पूर्वमेव प्रीवियस् वन तादृश प्रीवियस् वन तादृशाय शिष्याय किं करणीयमस्ति तादृशाय शिष्याय मया अथवा गुरुणा वेदान्तः अथवा किं ब्रह्म उपदेष्टव्यम् इत्यर्थः। अतः प्रशान्तचित्ताय शमान्विताय इत्यादिकं श्लोकम् आगतमस्ति। अग्रे सत्यं तत् कुत्रचित् मुण्डके अस्ति खलु प्रायेण मुण्डके अग्रे मुमुक्ष इदानीं नेक्स्ट अस्तु इदानीं किं चिन्त्यमानमासीत् अस्माभिः अनुबन्धचतुष्टयम् इत्यत्र आरब्धम् अधिकारिविषयसम्बद्धप्रयोजनं तत्र अधिकारी तद्विषये एतावत्पर्यन्तं चर्चा कृता। यः पुरुषः एवमस्ति then only he is eligible to understand or attain moksha otherwise he cannot is a understanding. Now what is the vishaya, what is the subject? Okay, I am eligible, let us think we are all eligible to learn Brahman or attain Brahman. Then what is the vishaya? Jiva Brahmaikyam Shuddha Chaitanyam Prameyam Tatra Eva Tatparyam. Ataha Mama Vishaya Asti Idanim Rugvedaha Adhyetavyah Yajurvedaha Adhyetavyah iti Mama Vishaya Nasti. अथवा अहं किमपि विश्वविद्यालयं गत्वा यत्किञ्चित् करोमि तादृशः विषयः नास्ति। अत्र विद्यमानः एकः एव विषयः शुद्धं चैतन्यम् अथवा जीवब्रह्मैक्यं मया तु ब्रह्मणा सह लीनः अहं भवेयं ब्रह्मणा सह इति चिन्तनं सः एव विषयः भवति अत्र वेदान्ते। तद्विना अन्यत् किमपि विचारः नास्ति। भवान् किम् अधीतुम् इच्छति इत्युक्तौ ब्रह्मैक्यं तदेव विषयः भवेत् सर्वात्मना। तर्हि सम्बन्धः कः? उपनिषदां तथा प्रमेयस्य ब्रह्मणः बोध्यबोधकभावसम्बन्धः। अस्तु तर्हि वेदान्तः उपनिषद् इति उक्तं खलु। उपनिषत् पुनश्च ब्रह्म विषयस्य पुनश्च अत्र विद्यमान उपनिषदादिकं तयोः द्वयोः कीदृशः सम्बन्धः वर्तते इति प्रश्नः। सः सम्बन्धः बोध्यबोधकभावसम्बन्धः। बोध्यं किं? ब्रह्म बोध्यं किं? बोध्यम् इत्युक्तौ यस्य विषये ज्ञानं भवेत् तद् बोध्यं। What I should understand, that thing is called bodhya. So how I will understand, or with what is the instrument to understand that particular thing is bodhaka. So Upanishad sarvada bodhakam bhavati, Brahma sarvada bodhyam bhavati. Evam. So atah Upanishad punascha Brahma ubhayoho madhye bodhya bodhaka bhava sambandha ityartha. Vishayah kaha jiva brahmaikyam vishayah ityartha. Next. Tarhi prayojanam kim? अधिकारी विषय संबंध अभूत इदानीं प्रयोजनं। तर्हि एतत् सर्वम् अधीत्य प्रयोजनं किं स्यात्? व्हाट इज द बेनिफिट इज अ क्वेश्चन। प्रयोजनं किम् इत्युक्तौ अज्ञानस्य निवृत्तिः। ब्रह्मज्ञानेन किं भवति? अज्ञानस्य निवृत्तिः एव खलु। ब्रह्मज्ञानम् अज्ञानस्य निवृत्तिः एकदा एव। प्रकाशेन तमः गच्छति तद्वदेव ज्ञानेन अज्ञानस्य निवृत्तिः इत्यर्थः। तेन किं? पश्यन्तु, स्वस्वरूप आनंद अवाप्तिः। सर्वत्र ते तथैव वदन्ति। ब्रह्मैक्यम् इत्यस्य अर्थः अन्यत्र कुत्रचित् किमपि पर्वतः भवति, हिमालय पर्वतः, तत्र गुहायाम् एकः परमात्मा विद्यते, मया तत्र गन्तव्यं नास्ति। स्वस्वरूप आनंद अनुभूतिः। अस्माकं स्वस्वरूपे अनुसन्धानं, तत्र एव निधिध्यासनं, तत्र एव अस्माकं चित्तैकाग्र्यं, तेन एव तत्र एव लीनता। तदेव प्रयोजनं। स्वस्वरूप आनंद मम याथार्थ स्वरूपं किं? मम याथार्थ स्वरूपम् अस्ति सत्यं ज्ञानम् अनन्तम् इति। तस्य अवगमनमेव प्रयोजनं भवति। ते कथं स्वस्वरूप आनन्दावाप्तिः इत्येव प्रयोजनम् इति वदन्ति इति चेत् तरति शोकम् आत्मवित् इति श्रुतिवाक्यम् अस्ति।
यः ब्रह्म जानाति सः शोकं तरति, शोकस्य पारं तारयति इत्यादिकम् आगतं खलु उपनिषत्सु। तद्वत् ब्रह्मवित् ब्रह्मैव भवति। ब्रह्मवित् किं भवति? ब्रह्मज्ञानी किं भवति? ब्रह्मज्ञानी एव भवति इत्यर्थः। ब्रह्मज्ञानी इति भिन्नं ब्रह्मज्ञानम् इति भिन्नं नास्ति। ब्रह्मज्ञानी ब्रह्मज्ञानी अथवा ब्रह्मज्ञानं ब्रह्मज्ञानम् एवं तदेव भवति सर्वात्मा। ब्रह्मविद् ब्रह्मैव भवति एतदपि प्रायेण मुण्डकमेव स्यात्, न स्मरामि। परन्तु उपनिषद्वाक्यमेव तत्तु जानामि। सोहम किमस्ति तत्? सोहम सोहम भगवो मंत्रविदेवास्मि नात्मवित्। किं कः अर्थः? भगवः, इट्स प्रेयर टू गुरु। हे गुरु और आचार्य, अहम मंत्रविदस्मि, सर्वं मंत्रं जानामि, मंत्रार्थं च जानामि, परन्तु अहम आत्मवित् नास्मि। नात्मवित् न आत्मवित्, अहम आत्मवित् नास्मि। मंत्रविदस्मि, अर्थवान् अस्मि, परन्तु अहम आत्मवित् नास्मि। सोहम भगवो, किं तत्? सोहम भगवो अग्रे किमस्ति? सोहम भगवो शोचामि तं मा भगवन् शोकस्य पारं तारयतु। मा इत्यस्य मा इति अर्थो न माम् इत्यर्थः। माम्, अतः एवं यः अहं मन्त्रवान् अस्मि, मां शोकस्य, अहं सर्वात्मना शोचामि। शोचामि इत्यस्य दुःखे प्रपञ्चे अस्मि। अहम शोकस्य पारम् इत्युक्तौ तीरम् इत्यर्थः। अतः एवं शोकं तीर्त्वा अतीत्य अग्रे गन्तुं साहाय्यं करोतु इत्यर्थः। तस्मात् तया श्रुत्या ज्ञायते अग्रे। इदानीम् एतावत्पर्यन्तम् अधिकारी विषय संबंध प्रयोजनं समाप्तम्। एतत् सर्वत्र वेदान्तेषु द्वैत अद्वैत विशिष्टाद्वैत यत्किञ्चित् स्वीकुर्वन्तु, अनुबन्धचतुष्टयं प्रायेण 95 99% एवमेव भवति। भिन्नं कुत्रापि भिन्नता न भवति। केवलं तेषाम् अन्तिमं किम् अस्ति? द्वैतम् अद्वैतं विशिष्टम् अद्वैतम् इत्यत्र केवलं भेदः, परन्तु कः अधिकारी तदेव। कः सम्बन्धः? सः एव विचारः। कः विषयः? किं प्रयोजनम्? एतत् सर्वं सामान्यतः तदेव भवति। इदानीं गुरोः उपसदनम्। एवं यः सिद्धः सर्वात्मना, इदानीं कः अर्थः इत्युक्तौ, प्रातःकाले छात्राः कथं कक्षार्थम् आगच्छन्ति? इदानीं प्रातः 9:00 अस्ति, मया एकः कक्षा स्वीकरणीया अस्ति। कथं छात्राः आगच्छन्ति? सम्यक् वैट् पैण्ट् शर्ट् इत्यादिकं कृत्वा, ऐरन् कृत्वा, स्नानादिकं कृत्वा, एवं विभूतिं संस्थाप्य, उपहारादिकं कृत्वा, पुस्तकादिकं स्वीकृत्य आगत्य उपविश्य एवम् उपविशन्ति। सायराम सर् इति वदन्ति। इदानीं वयं तथा स्मः इत्युक्तौ समग्रं अतः सः अधिकारी इति कथ्यते। कक्षायां सः अधिकारी। पञ्चमः उपसदनम् इत्युक्तौ गोयिङ्ग् नियर् टु हिम्। सो तद्वत् इदानीं ते सन्ति तत्र छात्राः। तद्वदेव ब्रह्म अनुभवितुम् अथवा ब्रह्म प्राप्तुं ये च सिद्धाः सन्ति, ते इदानीं गुरोः उपसर्पणम् इत्युक्तौ गुरोः निकटगमनम् इत्यस्य उपसदनम् इत्यर्थः। कथं गच्छन्ति? जनन मरण संसारानल संतप्तः दीप्तशिराः जलराशिमिव। उपहारपाणिः श्रोत्रियं, दट इज नॉट श्रोत्रोयं, दट इज श्रोत्रियं। ओके, श्रोत्रियं ब्रह्मनिष्ठं गुरुमुपसृत्य तमनुसरति। दीप्तशिरः इत्यस्य कः अर्थः? चिन्तयन्तु इदानीं कस्यचन शिरसि इत्युक्तौ शिरः केशः इत्यर्थः। तत्र अग्निः अस्ति, दहति, सः कुत्र गच्छति? जलं कुत्र अस्ति इति गच्छति। तद्वदेव दीप्तशिराः जलराशिमिव। कस्यचन पुरुषस्य शिरः दग्धः अस्ति, सः तद्दाहं निवारयितुं कुत्र गच्छेत्? जलराशिमेव गच्छेत्। तद्वत् जनन मरण संसार, जनन मरण रूप, जननं मरणं, मरणं जननम्, एवं यदस्ति आवर्तनं, तादृश आवर्तन रूप संसारे यः संसार अनलरूप संसारः अग्निवत् दह्यते सर्वान्। अतः तादृशः पुरुषः कुत्र गच्छति? यथा जलराशिं गच्छति दीप्तशिरा, तद्वत् अयं संसार अनलेन संतप्तः गुरोः निकटं गच्छति। कथं गच्छति? उपहारपाणिः इत्युक्तौ समित्पाणिश्रोत्रियं ब्रह्मनिष्ठं। समिदादिकम् इत्युक्तौ इतोपि कर्म न त्यक्तवान् खलु। काम्यं नित्यं नैमित्तिकञ्च कर्म अनुष्ठेयमस्ति। अतः समिदादिकं स्वीकृत्य गुरोः निकटं गत्वा वदति श्रोत्रियं ब्रह्मनिष्ठं। गुरुं ब्रह्मनिष्ठम् इत्युक्तौ ब्रह्मणि यस्य विश्वासः अस्ति तं प्रति गच्छति। यः ब्रह्मज्ञानी अस्ति
तम उपसृत्य तम उपसर्प्य वदति, तम अनुसरति। पश्यन्तु, तस्य निकटं गत्वा यथा गुरुः वदति तथा करोति इति न अर्थः। यतोहि गुरुः एतावता एव ब्रह्मज्ञानी अस्ति, अतः तादृशं गुरुम् अनुसरति, हि जस्ट फॉलोस्। सः शिष्यः केवलं गुरुम् अनुसरति, यथा गुरुः करोति तद्वदेव। गुरुः प्रातः 4 वादने उत्थाय अनुष्ठानादिकं करोति, शिष्यः अपि तथैव करोति इत्यर्थः, गुरुम् अनुसरति। एवं तर्हि तत्र अद्वैते केचन के तर्हि मुख्यतया गुरवः इति प्रश्नः। तत्र एतद्वयं श्लोकमस्ति, श्लोकद्वयमस्ति, पश्यन्तु। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्र पराशरं च। नारायण इत्युक्तौ महाविष्णुः इत्येव नारायण इत्यर्थः। पद्मभुवं तदनन्तरं वसिष्ठ ऋषिः, तस्य पुत्रः शक्तिः, तदनन्तरं तस्य पुत्रः पराशरः, अनन्तरं व्यासः, शुकः, गौडपदः, एवं तदनन्तरं गोविंद योगीन्द्र मतास्य शिष्यम्, अस्य शिष्य। पश्यन्तु, गौडपाद आचार्यः यः अस्ति तस्य पुत्रः शङ्करः नास्ति, तस्य शिष्यः अस्ति शङ्करः, अतः तस्य शिष्यं श्रीशङ्कराचार्यम्। अनन्तरं तस्य पुत्राः 4 के ते? पद्मपादः, हस्तामलकः, तोटकः इत्येवं। सुरेश्वरं ते त्यक्त्वा वार्तिककारः सुरेश्वरः खलु, अतः वार्तिककारः इत्येवं एतान् गुरून् सन्ततम् आनतोऽस्मि। एते मम गुरवः। अद्वैते तु अद्वैत गुरुपरम्परा अस्ति इयम्। एतान् अहं स्मरामि। पुनश्च कथं? सदाशिवसमारम्भाम्। एषा परम्परा कथमस्ति? गुरोः परम्परा इयं कथमस्ति? सदाशिवसम् आरम्भाम्, सदाशिवतः आरभ्यते परम्परा। शङ्कराचार्य मध्यमां, शङ्कराचार्यः मध्ये अस्ति, शङ्कराचार्यम् अनुसृत्य अग्रे कः अस्ति? अस्माकं गुरुः कः इदानीम् इति प्रश्नः। सदाशिवम् आरभ्य शङ्कराचार्यम् अनुसृत्य अग्रे आगत्य इदानीं मम डैरेक्ट् रूपेण गुरुः यः अस्ति, मम साक्षात् गुरुः यः अस्ति, तस्य पर्यन्तं तत्पर्यन्तं ये च गुरवः सन्ति तान् सर्वान् नमामि, वन्दे इत्यर्थः। अतः एषा गुरुपरम्परा। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। एतादृशीं गुरुपरम्पराम् अहं वन्दे, नमस्करोमि इत्यर्थः। ज्ञातम्? अग्रे नेक्स्ट्। इदानीं विषयद्वयं समाप्तमस्ति। प्रथमं तु अधिकारविषयसम्बन्धप्रयोजनम्, अनन्तरं तु गुरोः निकटं गच्छति इत्यर्थः। इदानीं तृतीयः प्रश्नः। तर्हि गुरुः कथं पाठयति इति प्रश्नः। गुरुः साक्षात् ब्रह्मज्ञानं, ब्रह्म तत्र अस्ति अन्विषतु इति न शक्यते खलु। तर्हि कथं सः पाठयति इति प्रश्नः। इति चेत् उच्यते अध्यारोप अपवादन्यायेन गुरुः शिष्यम् उपदिशति। एतद्वयं बहु मुख्यम् अस्ति, भवन्तः नोट् कर्तुं शक्नुवन्ति। अध्यारोपः अपवादः इति तद्विषये अग्रे चर्च्यते। अध्यारोपः इत्युक्तौ कः अर्थः, अपवादः इत्यस्य कः अर्थः, परिणामः, विवर्तः बहु आगच्छति। तत्सर्वं किं किम् इति अग्रे विस्तरेण चर्च्यते, चिन्ता नास्ति। तस्मै स विद्वान् उपसन्नाय सम्यक् प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषं वेद सत्यं प्रोवाच तां दट् शुड् बि तां तत्त्वतो ब्रह्मविद्यां। सो ब्रह्मविद्यां तस्मै शिष्याय सः उवाच। कीदृशरूपेण, कथं वदति? अध्यारोप अपवादन्यायेन। तत्र किम् अस्ति? द्वयम्। उपरि सर्पः अस्ति, अधः किम् अस्ति? रज्जु अस्ति। तत्र उपरि सर्पः एव सः, वित् रोप्, रैट्। सो अतः तदेव मया तद्दिने उक्तं। किम् उक्तं? नेक्स्ट् स्लैड् प्रति गच्छन्तु। नेक्स्ट् अस्तु। अतः पूर्वम् अरे अग्रे गतं वा पुनः? किं तदेव चलति, इट् विल् गो बै इट् सेल्फ्। ओके फैन्। अध्यारोपः इत्युक्तौ पुनः तत्रैव आगच्छन्तु भवन्तः। अध्यारोपः इत्युक्तौ अध्यारोपः इत्युक्तौ अयमर्थः। तद्दिने उक्तवान्, कुत्रचित् रज्जुः अस्ति, मम कृते न दृश्यते। अहं किं चिन्तयामि एकक्षणं, तत्र सर्पः स्यात्, अथवा भूमेः छिद्रं। भूमेः छिद्रम् इत्यस्य कः अर्थः? कुत्रचित् भवन्तः दृष्टवन्तः स्युः, यत्र एतत् सिमेण्ट् भवति खलु, तत्र एकं छिद्रं भवति। यदि सम्यक्
वाटरिङ्ग् इत्यादिकं न क्रियते तर्हि किं भवति, छिद्रं भवति। तत् भूछिद्रं वा रज्जुः वा इति न ज्ञायते तादृशरूपेण, अथवा सर्पः इत्यपि न ज्ञायते। अतः रज्जौ सर्पस्य आरोपः एव अध्यारोपः। असर्पभूतायां रज्जौ सर्पारोपवत् वस्तुनि अवस्तु आरोपः एव अध्यारोपः। इदानीं रज्जुः तत् सर्पः वा? नास्ति, रज्जुः एव। तर्हि कथम् अहं सर्पः इति पश्यामि? किमर्थं मया तथा द्रष्टव्यमस्ति इति प्रश्नः। तत्तु मह्यं न ज्ञायते। मम मनसि विद्यमान अज्ञानेन आवरकेण तमसा प्रायेण तत्र प्रकाशः नास्ति, विद्युत् नास्ति, अतः रज्जुम् अहं सर्पः इति चिन्तयामि। तद्वत् अज्ञानेन वस्तुनि ब्रह्मवस्तुनि अवस्तोः संसारस्य जडस्य संसारस्य जगतः आरोपः केवलम्। यदि रज्जुः अस्ति, हाँ रज्जुः एव इति ज्ञानं सामान्य साक्षात् ज्ञानं, ब्रह्मा अस्ति आत्मा अस्ति आत्मा इत्येव ज्ञानं केवलं ज्ञानं भवति। परन्तु रज्जुः रज्जुमहं सर्पः इति चिन्तयामि, तत्तु आरोपितं। केन? चैतन्येन आरोपितं नास्ति, अज्ञानेन आरोपितं। तद्वदेव ब्रह्मणि यः तत्र आत्मा इति अस्ति तस्मिन् आत्मनि मया तु जगद् आरोप्यते इत्यस्य कः अर्थः? तत्र सर्पः अस्ति वा? नास्ति, तर्हि जगदस्ति वा? नास्ति इत्यर्थः। याथार्थेन आत्मा एव सत्यं, तद्वदेव रज्जुरेव सत्यं, परन्तु आरोपित सर्प जगतः आरोपित सर्पः पुनः जगदस्ति। अतः जगतमहं पश्यामि, सर्पमहं पश्यामि। यावत्पर्यन्तं प्रकाशः नागच्छति तावत्पर्यन्तं सर्पः एव चिन्तयित्वा अहं तत्र न गच्छामि। यदा प्रकाशः आगच्छति, ओ अयं सर्पः न रज्जुः इति चिन्तयित्वा तत्र गच्छामि। तद्वदेव यथा ज्ञानं भवति, ओहो अहं संसारमेव सत्यम् इति चिन्तितवान्, एतत्तु अयं संसारः आत्मा न, अयं तु ज्ञानं न इति धिया यदा प्रकाशः ज्ञानम् आगच्छति तदानीं संसारभ्रमः निवर्तते, ब्रह्म च किं ब्रह्मानुभवः भवति इत्यर्थः। अग्रे अध्यारोपः अग्रे इत्युक्तौ अध्यासः अपि अध्यारोपः एव। अध्यासः इत्यस्य कः अर्थः? अध्यासभाष्यमिति वर्तते ब्रह्मसूत्रे। शङ्कराचार्याः ब्रह्मसूत्राणाम् आरम्भे अध्यासभाष्यमिति लिखन्ति, कामेण्ट्री एव। तत्र कथं माया, कथम् अज्ञानम् इति विषये अज्ञानस्य विवरणात्मकविश्लेषणमेव अध्यासभाष्यरूपेण कथ्यते। सः अध्यासः एव अध्यारोपः, अज्ञानम् इत्यर्थः अध्यासः इत्यस्य। पूर्वं यत् दृष्टं तस्य एव स्मरणं। तर्हि इदानीम् एकः प्रश्नः अस्ति। रज्जुः तथा अस्ति खलु, बहु एतद् भवति, तत्र सर्पस्य एव आरोपः किमर्थम् इति प्रश्नः। पूर्वं कदाचित् मया सर्पः दृष्टः, ओहो सर्पः अपि एवं भवितुं शक्यते, अतः रज्जुः सर्पः एव इति सर्पस्य स्मरणेन किं भवति? याथार्थेन विद्यमानरज्जौ अहं सर्पम् आरोपयामि। केन? स्मरणेन केवलं, तत्तु ज्ञानेन न। उदाहरणार्थं पश्यन्तु, रजतं पूर्वं दृष्टं। I have seen silver in a shop. How it will be? It will be shining. Silver, gold, whatever you take, which is shining. Okay, glass piece also you can take. That will be shining. I have seen it. Okay, I have seen it. Aham दृष्टवान् पूर्वं, रजतं पूर्वं दृष्टवान्। तर्हि तस्य रजतस्य गुणः कः इत्युक्तौ तस्य प्रकाशनादिगुणाः स्मृतौ अस्ति, मम स्मरणे अस्ति। इदानीं भवन्तः पश्यन्तु, एकं सिल्वर् अस्ति, किमपि चैन् अस्ति, तत् धृत्वा धृत्वा किम् अभूत्? तस्य प्रकाशगुणः नास्ति। इदानीं यदि एकः तत्र स्थापयति चेत् दिस् इस् नाट् सिल्वर्, दिस् इस् अल्यूमिनियम्, यु आर् सेयिङ्ग् एस् इट्स् सिल्वर्, बट् एक्चुअली दट् इस् सिल्वर् ओन्ली, बट् that is not shining now. Why I am thinking that is not silver? Because it is not shining now. That's all right. The same way, but इत्युक्तौ कः अर्थः? रजतम् इत्युक्तौ तत्र प्रकाशः भवेत् इत्यर्थः, सत्यं खलु? तद्वदेव यत्र यत्र प्रकाशः इत्युक्तौ शैनिङ्ग् भवति खलु कदाचित्, एवं तादृश प्रकाशनादि वस्तु पश्यामि चेत् तत् रजतमेव इति मम चिन्तनं। तथैव अहं स्मृतिरूपेण मम स्मरणे विद्यमानाः प्रकाशनादि रजतगुणाः कुत्र आरोप्यते? तत्र शुक्तौ, समुद्रस्य पार्श्वे विद्यमानशुक्तौ रजतस्य गुणाः मम स्मरणे स्थिताः आरोप्यते. I am going to attach these kind of qualities of silver into that
shell which is there on the beach. But actually, is that a silver? No, that is a shukti, that is a shell, that's all. Tadvat ityukto atasmin tadbuddhihi. Tat ityukto brahma. Brahma buddhihi kutra atasmin. यत सत्यम नास्ति, यद असत्यम अस्ति, यत ब्रह्मा नास्ति, यत संसारः जगदस्ति, तत्र जगतः संसारस्य उपरि तस्य ब्रह्मणः आरोपः एव अध्यारोपः. अवगतं वा? तावदेव विचारः. नेक्स्ट. तर्हि Atma on the on this world. No, I am not superimposing Atman into word. The world into Atma. So that means I'm supposing that I exist, Atma exists, and so three things are existing. No, not like that. Because unless I am there, I am imposing. I am superimposing, world on Atma. No, which means we are proving the existence of three things. No, I don't know Atman at all. Okay, I don't know Atman at all. Just I am accepting the word, that's all. I don't know, actually I don't know anything. Atman is there or not, I don't know. The same way, I don't know that is silver, but just I am superimposing silver on a particular thing. After going near, then I understand the existence of shell, shukti. Isn't it so? If I know already shell is there, why should I superimpose some Rajata into Shukti? So once I realize God, once I realize there is no silver, that is Shukti, then that Rajata, silver thinking, superimposing of silver has gone. After understanding only, the same way, after understanding Atman, then only this Ajnana of word will go. I mean, the Jagat Chintanam will go. That is it. Okay. That special grace of Guru was needed. Yes. Unless and until the Guru graces. That is what? That's like Swami has graced the Bhakti and Sadhu. There is special grace. Yes. Only that ignorance will go and will तदेव तदर्थमेव दक्षिणामूर्ति स्तोत्रेपि तदेव उक्तं खलु. यः मुद्रया भद्रया इत्युक्तौ सः एव अर्थः. प्रसादेन गुरोः प्रसादेन एव सिद्ध्यति. यद्यपि मम even if I'll apply all of my logics to understand Tattvamasi, Aham Brahmasmi, all those things, my logic will remain, but Brahman won't be attained unless Guru Upadesha and Guru's grace is there on me. Guru's grace, that is must. That's the reason they say Guru's importance is there in that way. Okay. Astu. Idanim tarhi vastu kim etavat paryantam uktam. Vastu, the thing. What is that thing is the question. Tataha vastu satchidanandadvayam brahma. Sat chit ananda swarupam advayam. Yatra there is no difference between some things. That is what Brahma. Then only Brahma is a single thing. I mean, my question is that apart from Brahman, nothing is single, everything is double only. That is a question. That is right only. Only one thing which the Brahman that is single or advaya, only one. Other than Brahman, everything is different only. Bhinnaha only. Bhinna chintanam only. Satyam khalu. Kimartham ityukto jagatah. Jagati aham sarvatmana bhinna rupena eva chintayami. Tat kimapi asandha, etat kimapi bhinnat, etat kim evam sarvam aham bhinna rupena chintayami. Atah advayam kevalam brahma bhavitum arhati natu anyat kimapi. Ajnanadi sakala jada swarupah avastu kim. Ajnanadi ityukto ajnana etc. whatever is there, everything sakala jada swarupah. Tari aham jadaha va ajadaha va iti prashna. Kim bhavan bhavati jadaha va. यदि अहम जड़ः न इति वदामि तर्हि चैतन्यमेव चैतन्यं त्यजामि चेत् जडमेव सर्वम्. अतः ते तथा उक्तवन्तः सकल जडस्वरूपः अवस्तु इत्यर्थः. That is what, if there is no, that is the reason. Chaitanya and Jada, only two things. Even in Jada, Chaitanya is there, which means
you are seeing that chair and telling that is jada because it's not able to move. So Chaitanya is there also, and I can move. So I am also having not in that way. I am also jada. That is also jada. I am showing my Chaitanya's existence, but that is not able to show. But everywhere Chaitanya is same. It is there always. Okay. So if you take out that Chaitanya, then remaining thing is jada only. Everything. I might be showing that Chaitanya's existence, but that is not showing. That doesn't mean that is not having Chaitanya, no? Like that. So for example, tree is there. Okay. Chaitanya is there or not? We know it's growing. It cannot move like chair, right? No. So then it must be jada. No, no, no. Chaitanya is there in that way. So then parvataha, Chaitanya is everywhere. Whatever you take, everywhere Chaitanya is there. That is what. Ataha chara achara vastu. Chara chara samagra chara chara इत्युक्तौ चरः इत्युक्तौ चलति अचरः इत्युक्तौ न चलति अतः जड निर्जड इत्यस्य अपेक्षया चर अचर वस्तुषु ब्रह्मणः चैतन्यस्य अस्तित्वम् अस्तित्वं विद्यते इत्यर्थः दैट्स व्हाट करेक्ट that is a question. So in that way, when we take, okay, I will cut my hand and throw away. In that hand, Chaitanya is there or not? What do you say? So yes, like that. Otherwise, we should say Chaitanya here also and that also. Explanation is like that only in Vedanta. If you cut a branch from a tree, then in that, that cut and, we have thrown that branch away. Chaitanya is there or here? Where is Chaitanya? Here also, there also. That's all. Everywhere Chaitanya is there. That is the understanding. In science also it is there. In science also. The whole matter, 90 meter engineering, Yes. everything is in motion. There will be electrons, protons, Yes. neutrons, and Yes. protons, neutrons, nucleus, electrons continues going. On the table, wood, everywhere. Yes. So that is what Vedanta says is Chaitanya. Yes. So electrons keep going. Even inanimate particles also. Yes. In the cells, if the hand is cut, there will be Chaitanya. Chaitanya. Yes. Because it will be electrons going around the nucleus. Correct. Science also agrees. Same. Same. Yes. Yeah. अतः सकल जडस्वरूपः अवस्तु इति सिद्धं. कथं सदैव सौम्येदमग्र आसीत् सत्यं ज्ञानमनन्तं ब्रह्म इत्येवं श्रुतिवाक्यानि सन्ति. तस्मिन् सति इत्युक्तौ सदात्मके चिति चिदात्मके ब्रह्मणि आनन्दात्मके ब्रह्मणि वस्तौ तस्मिन् वस्तौ अवस्तोः जगतः आरोपः एव अध्यारोपः. अल्टिमेटली अध्यारोप मीन्स दिस थिंग. The unreal thing is going to be superimposed on the real thing is adhyaropa. That's all. Okay, next. अज्ञानं सदपि न असदपि न. तर्हि अज्ञानं कम् अस्ति? अध्यारोपः इति उक्तं खलु. कथम् अस्ति, कीदृशम् अस्ति इति प्रश्नः. तत् सदपि न असदपि न. One or the other thing it should be. That is also not there. This is also not like. That is a question now. अतः सन्नाप्य सन्नाप्य उभयात्मिकानो फ्रॉम देयर महाद्भुत अनिर्वचनीय ख्याति. अतः एव वेदान्तिनः वदन्ति अनिर्वचनीय ख्यातिवादः इति बहु प्रमुखः वादः वर्तते. अयं विचारः भिन्नः. द्वैतिनः मतः भिन्नः अस्ति. अद्वैतिनां सर्वेषामपि भिन्नः वर्तते. केचन वदन्ति किं तत् ख्यातिवादः अनिर्वचनीय ख्यातिः तद्वदेव भिन्नाः ख्यातयः आगच्छन्ति. एतत् ख्यातिवादम् अहम् अग्रे स्वीकृतवान् अस्मि. पुनः तद्विषये वयं विस्तृतरूपेण चर्चां कुर्मः. तत्र अद्वैतिनः अनिर्वचनीय ख्यातिः इति वदन्ति. तद्वत् एव द्वैतिनः भिन्नरूपेण कथयन्ति. नैयायिकाः मीमांसकाः इत्येवं भिन्नभिन्न दार्शनिकाः भिन्नरूपेण कथयन्ति, अज्ञानं वर्णयन्ति. तदग्रे मायायाः विचारः यदा आगच्छति तदा विस्तरेण वदामः. अज्ञानं तु त्रिगुणात्मकं सत्वरजस्तमो गुणात्मकं ज्ञानविरोधी. तावदेव. अज्ञानम् इत्युक्तौ ज्ञानविरोधी इत्यर्थः. कीदृशं भवति? ब्रह्मणः स्वरूपम् उक्तं सत्यं ज्ञानम् अनन्तं ब्रह्म. तर्हि अज्ञानस्य स्वरूपं किं? सत्वरजस्तमो गुणात्मकमेव अज्ञानं. यत्र सत्व रजः तमः गुणत्रयं भवति तदेव अज्ञानं, तदेव माया, तदेव प्रधानं, तदेव प्रकृतिः. किं वा कथयन्तु, तदेव प्रकृतिः माया येन जगतः सर्जनं भवति इत्यर्थः. तावदेव. अहं न जानामि. कथम्? अहं न जानामि इत्यनुभवः. सामान्यतः अनुभवः तथैव अस्ति. तदेव एकं वदन्ति खलु, यदि भवन्तः कक्षायां भवन्तः यत्किञ्चित् प्रश्नं पृच्छन्तु छात्रान्,
सर्वेपि एकम् उत्तरं समानरूपेण वदन्ति. What is that answer? I don't know is the answer. Same way. So अज्ञानम् अहं न जानामि इति अनुभवः एव ज्ञानविरोधः इति दर्शयति इत्यर्थः. कथं? देवतात्मशक्तिं स्वगुणैः निगूढां स्वगुणैः आत्मशक्तिं निगूहति. कुत्र अस्ति इदं वाक्यं? देवात्मशक्तिं स्वगुणैर्निगूढां. स्मृतौ अस्ति कुत्रचित्. अतः देवात्मशक्तिम् इत्युक्तौ आत्मशक्तिं स्वगुणैः निगूहति इत्युक्तौ कथं तत् किमपि स्वीट् भवति खलु, किमपि खादन्ति, चपाती रूपेण भवति, अन्तः बहु स्वीट् भवति, तत् कथं निर्माणं कुर्वन्ति? ओब्बट्टु कथं निर्माणं कुर्वन्ति? एकं नार्मल् चपाती भवति, तस्य अन्तः किमपि स्वीट् संस्थापयन्ति, सत्यं खलु? भवन्तः एवं फोल्ड् कृत्वा तदेवमेवं कृत्वा पुनः कुर्वन्ति ओब्बट्टु इत्यादि. यदि भवन्तः अन्तिमं तस्य परितः वर्तते खलु, तत् खादन्ति चेत् मधुरम् अनुभूयते वा? न भवति. अतः अन्तः विद्यमानस्य मधुरस्य शक्तिः यदि तद् खादामः तदानीं ज्ञायते. अतः बहिः आवृत्य यत् तिष्ठति नार्मल् वीट् गोधि, ओके, तद् आवृत्य तिष्ठति, तद् अन्तः विद्यमानस्य मधुरस्य शक्तिं बहिः न प्रेषयति इत्यर्थः. तद्वत् आत्मानम् आवृत्य या माया तिष्ठति सा आत्मनः गुणं बहिः न प्रेषयति इत्यर्थः. तावदेव. अतः निगूहति. किमर्थं? नाहं प्रकाशः सर्वस्य योगमाया समावृतः. कुत्र अस्ति? गीतायां. गीता. नाहं प्रकाश. तर्हि कृष्ण भगवान् आत्मन् हिमसेल्फ ही सेस् I am not available for everyone. किमर्थं? नाह सर्वस्य अहं प्रकाशः न इत्युक्तौ कः अर्थः? अहं मयि प्रकाशः नास्ति इति न अर्थः. सर्वेषां कृते प्रकाशः न भवामि इत्यर्थः. किमर्थं? सर्वेषु योगमाया वर्तते, अथवा योगमाया माम् आवृत्य तिष्ठति, सा सर्वेभ्यः न यच्छति मम प्रकाशम् इत्यर्थः. तद्वदेव मेघ सूर्यप्रकाशवत्. सूर्यस्य प्रकाशः अस्ति. सूर्यमण्डलम् इत्युक्तौ बहु बृहत् अस्ति खलु. यदि एकं फुट्बाल् संस्थापयन्ति तस्य पुरतः एकं किं तत् ससंशीलसं लघु बीजं संस्थाप्य तावदस्ति भूमण्डलं. तर्हि एकः मेघः सूर्यस्य अधः गत्वा समग्रसूर्यमण्डलमेव आवृत्य तिष्ठति इव भाति. याथार्थेन तथा भवति वा? न भवति खलु. तद्वदेव महान् अस्ति आत्मा, तस्य परितः योगमाया इति या कथ्यते सा आवृत्य तिष्ठति इत्युक्तौ सा तिष्ठति इत्यर्थः. अतः अस्माकं कृते तस्य ब्रह्मणः आत्मनः ज्ञानं सुलभतया न प्रकाशः भवति, सः न प्रकाशते अस्मभ्यम् इत्यर्थः. योगमाया आवृतः आत्मा सर्वेभ्यः प्रकाशः न इत्यर्थः. अग्रे तर्हि एवम् अज्ञानस्य स्वरूपं ज्ञातं. किम् अस्ति अज्ञानस्य स्वरूपं? पूर्वम् उक्तं खलु. अज्ञानस्य स्वरूपं किम्? ज्ञानस्य स्वरूपं सत्यं ज्ञानम् अनन्तं ब्रह्म. तर्हि अज्ञानस्य स्वरूपं किम्? एकवारं प्रीवियस् सत्त्वरजस्तमो गुणात्मकं तदेव उक्तं. नेक्स्ट. नेक्स्ट. Again it started going back. एतदेव अज्ञानं द्विधं. सो एतादृशम् अज्ञानं द्वयं. कीदृशं तर्हि इति प्रश्नः. आत्मा भिन्नः न. सम्यक् शृण्वन्तु. आत्मा कदाचिदपि भिन्नः न भवत्येव. आत्मा सर्वात्मना एकः एव. एकः एव आत्मा भवति. परन्तु अज्ञानं भिन्नं भवति. अतः सर्वत्र एकमिति व्यवहारः न अनुभूयते. यतः अज्ञानं भिन्नम् अस्ति, अतः अस्माकं कृते आत्मा एकः इति ज्ञानं न भवति. अज्ञानमेव आत्मानम् आवृत्य तिष्ठति. अज्ञानेन एव सर्वेपि बन्धिताः इत्यतः अज्ञानेन वयं सर्वे अपि आत्मनः एकत्वं ज्ञातुं न शक्नुमः इत्यर्थः. तर्हि कीदृशं तद्वयं? समष्टि अज्ञानं, व्यष्टि अज्ञानम् इति द्वयं. स्मरन्ति वा? तत्र पूर्वम् आगतम् आसीत् खलु अष्टमूर्त्यात्मकस्वरूपवर्णने व्यष्टि समष्टि इत्यादिकं. तत्र समष्टिः इत्युक्तौ एकम् इत्यर्थः. जलाशयः समष्टिः, जलबिन्दुः आकाशात् पतति, सः व्यष्टि जलम् इति सः. अतः समष्टिः इत्युक्तौ एकं, व्यष्टिः इत्यस्य अनेकम् इत्यर्थः.
इंद्रो मायाभिः पुरुरूप ईयते इंद्रः मायया तदेव इंद्रो मायाभिः पुरुरूप इत्युक्तौ बहुरूप इत्यर्थः। इंद्रः इत्यस्य आत्मा इति स्वीकुर्वन्तु, माया इत्युक्तौ अज्ञानम् इति स्वीकुर्वन्तु। मायया आवृतः इंद्रः मायया आवृतः इत्यतः बहुधा बहुप्रकारैः सः स्वात्मानं दर्शयति। किमर्थं? मायया आवृतः इत्यर्थः। तद्वदेव आत्मा अपि मायया आवृतः सन् भिन्नरूपेण द्वयम् अस्ति अथवा बहु अस्ति इति अस्माकं कृते ज्ञायते। याथार्थेन आत्मा एकः, अज्ञानं द्वयम्। समष्टि व्यष्टिरूपेण, समष्टि इत्युक्तौ समस्तं, व्यष्टि इत्युक्तौ व्यस्तं, भिन्नं भिन्नम् इत्यर्थः। नेक्स्ट् गच्छन्तु एकवारम्। इदानीं तदेव उदाहरणरूपेण व्यष्टि समष्टि इत्यस्य विवरणं क्रियते। तर्हि समष्टि व्यष्टि इति भेदः किमर्थम् इति एकः प्रश्नं मनसि धरन्तु। वै वी हैव टू थिंक one and two or one and many? Why we have to think that, or how that oneness and many, these kind of knowledge we are going to have is the question. So with the examples they will explain. उदाहरणे सह ते कथं भवति इति अग्रे निरूपयन्ति। अग्रे अनुवर्तयामः एतद्विषये। श्वः एतद्विषये निरूपयामः। शांति शांति शांति।